नारायणा अखिलगुरो भगवन्नमस्ते। स्तम्भे कट्टयतो हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्डकुण्डकुहरो कोरस्तवाभूद्रवः। श्रुत्वा यं किल दैत्यराजहृदये पूर्वं कदाभ्यश्रुतं कम्ब कश्चन शम्पपादचलितो व्यम्भोजपूर्विष्टरात्। तैथे दिक्षु विसृष्टचक्षुषि महा सम्भ्रम्भिणी स्तम्भदः सम्भूतं न मृगात्मकं न मनुजा कारं वभुस्ते विभो। किं किं भीषणं एतत्पुदमिति व्युत्प्रान्तचित्तेषु रे विष्भूर्जत्तवलोक्ररोमविगसत् वर्ष्मा समाजृम्पदाः। तप्तस्वर्णशवर्णकूर्णतथिरु काक्षं सठाकेशर प्रोक्तं पप्रनिकुम्बिता परमहो जीयाथ वेदं बभुः। व्यातव्याप्तमहातरीशकमुगं कट्कोक्रवल्गन्महा जिह्वा निर्गमदृश्यमानसुमहा दंष्ट्रायुघोटामरम्। उत्सर्बत्वलिपङ्गभीषणहनु ह्रस्वस्तवीयस्तर ग्रीवं पीवरदोषतोद्गदनक घ्रूरांशुधूरोल्पनं व्योमोल्लङ्घिगणागणोपमगन प्रत्वाननिर्धावित स्पर्धालुप्रघरं नमामि भवद स्तं नारसिंहं वभुः। नूनं विष्णुरयं निहन्यमुमिथि प्राम्यद्गदाभीषणं तैत्येन्द्रं शमुपात्रवन्तमतृदाः धोप्यां पृथुप्याममुं वीरो निर्गलितोदकट्कपलकौ गृह्णन् विचित्रश्रमान् व्यावृण्वन् पुनराबपादभुवन क्राशोऽत्यदं त्वामहो। प्राम्यन्तं तिदिजातमं पुनरभि प्रोद्गृह्य धोप्यां जवाद् द्वारे तोरुयुखे निपात्य नगरान् व्युत्काय वक्षो भुवि। निर्भिन्तन्नदिगर्भनिर्भरकलत् रक्ताम्बुभत्तोत्सवं पायं पायमुदैरयो बहुजहत् संहारि सिंहारवान्। त्यक्त्वादं हतमाशुरक्तलहरी शिक्तो न मत्वर्ष्मणि प्रत्युत्पत्य समस्तदैत्यपडलीं चाश्वाथ्यमाने त्वयि। प्राम्यद्भूमिविगम्पितां पुदिकुलं व्यालोलचैलोत्करं प्रोत्सर्बत्कचरं चराचरमहो दुस्तामवस्थां तदौ। तावन्मांसवभाकरालवभुषं कोरान्त्रमालातरं द्वां मध्ये शबमित्तरोषमुषितं दुर्वारकुर्वारवम्। अभ्येदुं न शशागोऽपि भुवने तूरे स्थिताभीरवः शर्वे शर्वविरिञ्च वाशवमुखाः प्रत्येकमष्टोशत। भूयोऽभ्यक्षधरोषधाम्नि भवति ब्रह्माज्ञया बालके प्रह्लादे पदयोर्नमत्यबभये कारुण्यपाराकुलः। शान्तस्त्वं करमस्य मूर्तिशमताः स्तोत्रैरतोकायतः तस्या कामधियोभिते निदवरं लोकाय चानुग्रहम्। एवं नाडितरौद्रचेष्टितविभो श्रीताबनीयाभित श्रुत्यन्तस्फुटगीतशर्वमहिमन् अत्यन्तशुद्धाकृते। तत्तादृङ्निखिलोत्तरं पुनरहो कस्त्वां परो लङ्कयेत् प्रह्लादप्रिय हे मरुत्पुरपथे शर्वामयात् पाहि माम्। भक्ता प्रिय हे मरुत्पुरपथे शर्वामयात् पाहि माम्। भक्ता प्रिय हे मरुत्पुरपथे शर्वामयात् पाहि माम्।